श्रीमन्नारायणीयं दशकं 74। सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुम् प्रापो राजपथं चिरश्रुतिधृत व्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिगलैराकृष्यमाणो नु किम् त्वत्पादद्युतिवत्सरागसुभगास् त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत् हारिण्यस्त्वदुरस्थलीव दयिते मन्दस्मितप्रौढिवन् नैर्मल्योलस्ताः कचौघरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैर्मोदम् प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकम् कञ्चित्पटीम् प्रार्थयन् कस्ते दास्यति राजकीयवसनम् याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृधा सोऽप्याप पुण्याम् गतिम् भूयो वायकमेकमायतमतिम् तोषेण वेषोचितम् दाश्वांसं स्वपदम् निनेथ सुकृतम् को वेद जीवात्मनाम् मालाभिस्तबकैस्तवैरपि पुनर्मालाकृता मानितो भक्तिम् तेन वृताम् दिदेशिथ पराम् लक्ष्मीम् च लक्ष्मीपते कुब्जामब्जविलोचनाम् पथि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास् तस्याम् महान्तम् हृदि चित्तस्थामृजुताम् अथ प्रथयितुम् गात्रेऽपि तस्या स्फुटम् गृह्णन्मञ्जुकरेण तावज्जगत्सुन्दरीम् तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चिद्ददते स्म शक्त्यनुगुणम् ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठम् वतः यतोऽद्य विपुलाम् आर्तिम् व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् आलेपदात्र्या तया दूरात् कातरया निरीक्षितगतिस्त्वम् प्राविशो गोपुरम् आघोषानुमितत्वदागममः हर्षोल्ललद्देवकी वक्षोजप्रगलत्पयोरसनिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीम् महोत्सववतीम् कोदण्डशालाम् व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितम् वरधनुर्मामेति वादात् पुरः प्रागृह्णाः समरोपयः किल समाक्राक्षीरभाङ्क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपथुस्तदुदितः कोदण्डखण्डद्वयी चण्डाभ्याहतरक्षिपूरिशरवैरुत्कूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदम् प्रविचरन् सायम् गतो वाटिकाम् श्रीदाम्ना सह राधिका विरहजम् खेदम् वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनाद् वातेश संरक्ष माम्। श्रीहरये नमः।